उदयरविसहस्रद्योतितं रूक्षवीक्षम् प्रलयजलधिनादं कल्पकृद्वह्निवक्त्रम् सुरपतिरिपुवक्षश्छेदरक्तोक्षिताङ्गम् प्रणतभयहरं तं नारसिंहं नमामि। प्रलयरविकरालाकाररुक्चक्रवालम् विरलयदुरुरोचीरोचिताशान्तराल प्रतिभयतमकोपात्युत्कटोच्चाट्टहासिन् दह दह नरसिंहासह्यवीर्याहितं मे। सरसरभसपादापातभाराभिराव प्रचकितचलसप्तद्वन्द्वलोकस्तुतस्त्वम् रिपुरुधिरनिषेकेणेव शोणाङ्घ्रिशालिन् दह दह नरसिंहासह्यवीर्याहितं मे। तव घनघनघोषो घोरमाघ्राय जङ्घा परिघमलघुमूरुव्याजतेजोगिरिञ्च घनविघटितमागाद्दैत्यजङ्घालसङ्घो दह दह नरसिंहासह्यवीर्याहितं मे। कटकि कटकराजद्धाटकाग्र्यस्थलाभा प्रकटपटतटित्ते सत्कटिस्थातिपट्वी कटुककटुकदुष्टाटोपदृष्टिप्रमुष्टौ दह दह नरसिंहासह्यवीर्याहितं मे। प्रखरनखरवज्रोत्खातरूक्षारिवक्षः शिखरि शिखररक्तैराक्तसन्दोहदेह सुवलिभशुभकुक्षे भद्रगम्भीरनाभे दह दह नरसिंहासह्यवीर्याहितं मे। स्फुरयति तव साक्षात् सैव नक्षत्रमाला क्षपितदितिजवक्षो व्याप्तनक्षत्रमार्गम् अरिदरधरजान्वासक्तहस्तद्वयाहो दह दह नरसिंहासह्यवीर्याहितं मे। कटुविकटसटौघोद्घट्टनाद्भ्रष्टभूयो घनपटलविशालाकाशलब्धावकाशम् करपरिघविमर्दप्रोद्यमं ध्यायतस्ते दह दह नरसिंहासह्यवीर्याहितं मे। हठलुठदलघिष्ठोत्कण्ठदष्टोष्ठविद्युत् सटषठकठिनोरः पीठवित्सुष्टुनिष्ठाम् पठति नु तव कण्ठाधिष्ठघोरान्त्रमाला दह दह नरसिंहासह्यवीर्याहितं मे। हृतबहुमिहिराभासह्यसंहाररंहो हुतवः बहुहेति ह्रेषिकानन्तहेति अहितविहितमोहं संवहन् सिंहमास्यम् दह दह नरसिंहासह्यवीर्याहितं मे। गुरुगुरुगिरिराजत्कन्दरान्तर्गते वा दिनमणिमणिशृङ्गे वान्तवह्निप्रदीप्ते दधदति कटुदंष्ट्रे भीषणोज्जिह्ववक्त्रे दह दह नरसिंहासह्यवीर्याहितं मे। अधरितविबुधाब्धिध्यानधैर्यं विदीध्यत् विविधविबुधधी श्रद्धापितेन्द्रारिनाशम् विदधदति कटाहोद्घट्टनेद्धाट्टहासम् दह दह नरसिंहासह्यवीर्याहितं मे। त्रिभुवनतृणमात्रत्राणतृष्णं तु नेत्र त्रयमतिलघितार्चिर्विष्टपाविष्टपादम् नवतररविताम्ब्रं धारयन् रूक्षवीक्षम् दह दह नरसिंहासह्यवीर्याहितं मे। भ्रमदभिभवभूभृद्भूरिभूभारसद्भिद् भिदनवविभवभ्रूविभ्रमादभ्रशुभ्र ऋभुभवभयभेत्तर्भासि भो भो विभाभिः दह दह नरसिंहासह्यवीर्याहितं मे। श्रवणखचितचञ्चत्कुण्डलोल्लासिगण्ड भ्रुकुटिकटुललाटश्रेष्ठनासारुणोष्ठ वरदसुरदराजत्केसरोत्सारितारे दह दह नरसिंहासह्यवीर्याहितं मे। प्रविकचकचराजद्रत्नकोटीरशालिन्। गलगतगलदुस्रोदाररत्नाङ्गदाढ्य। कनककटककाञ्ची सिञ्जिनी मुद्रिकावन्। दह दह नरसिंहासह्यवीर्याहितं मे। हरिदरमसिखेटौ चापबाणे गदां सन्। मुसलमपि कराभ्यामङ्कुशं पाशवर्यम्। करयुगलधृतान्त्रस्रग्विभिन्नारिवक्षो। दह दह नरसिंहासह्यवीर्याहितं मे। चट चट चटदूरं मोहय भ्रामयारीन्। कडि कडि कडिकायं ज्वारय स्फोटयस्व। जहि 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 वेगं शात्रवं सानुबन्धम्। दह दह नरसिंहासह्यवीर्याहितं मे। विधिभव विबुधेश भ्रामकाग्निस्फुलिङ्ग। प्रसवि विकटदंष्ट्रोज्जिह्ववक्त्रत्रिनेत्र। कलकल कलकामं पाहि मां ते सुभक्तम्। दह दह नरसिंहासह्यवीर्याहितं मे। कुरु कुरु करुणां तां साङ्कुरां दैत्यपोते। दिश दिश विशदां मे शाश्वतीं देवदृष्टिम्। जय जय जयमूर्ते नार्तजेतव्यपक्षम्। दह दह नरसिंहासह्यवीर्याहितं मे। स्तुतिरियमहितघ्नी सेविता नारसिंही। तनुरिव परिशान्ता मालिनी साभितोलम्। तदखिलगुरुमाग्र्यश्रीधरूपालसद्भिः। सुनियमनयकृत्यैः सद्गुणैर्नित्ययुक्ता। उदयरविसहस्रद्योतितं रूक्षवीक्षम्। प्रलयजलधिनादं कल्पकृद्वह्निवक्त्रम्। सुरपतिरिपुवक्षश्छेदरक्तोक्षिताङ्गम्। प्रणतभयहरं तं नारसिंहं नमामि। लिकुचतिलकसूनुः सद्धितार्थानुसारी। नरहरिनुतिमेतां शत्रुसंहारहेतुम्। अकृतसकलपापध्वंसिनीं यः पठेत्ताम्। व्रजति नृहरिलोकं कामलोभाद्यसक्तः। इति श्रीमत्कविकुलतिलक श्रीत्रिविक्रमपण्डिताचार्यविरचिता श्रीनृसिंहस्तुतिः।